Good morning. Myself, Miss Neha Sukumar Patil from BMS first year. My roll number is 68. I am here to recite shlokas from Ashtanga Hridaya, Adhyaya 6, Annaswarupa Vijnaniya Adhyaya, 51 shloka. Hans Saras Kadamba बक कारण्डव प्लवाः बलाकोत्क्रोश चक्रान्व मुद्गुक्रौञ्चादयोपचराः। 52 श्लोका। मत्स्यारोहितपाठेन कूर्म कुम्भीरकर्कटाः। 53 श्लोका। शुक्तिशङ्गो कशफरीवर्मिचन्द्रिका चूलुकीनक्रमकर शिशुमारतिमिङ्गिला। 54 श्लोका। योनिष्वज्वामि व्यामिश्र गोचरत्वादनिश्चिते आद्यान्त्याजाङ्गलानुपा मध्यौ साधारणौ स्मृतौ। 55 श्लोका। तत्र बद्धमला शीतो लघ्वो जाङ्गलाहिता पित्तोत्तरे वातमध्ये सन्निपाते कफानुगे। Thank you.